हरि ओं प्रिय छात्राः, पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। प्रिय छात्राः, वयं DSCRT संस्थया विद्यागम योजनायाः संवेदमालिकायां शिक्षणस्य अवगमनं कुर्वन्तः स्मः। विविधेषु विषयेषु अवबोधनं भवति। अत्र बोधनस्य अवकाशः प्रदत्तः, भवन्तः सर्वे जानन्ति। अद्य वयं दशमी कक्षायाः संस्कृतपाठस्य अवलोकनं कुर्मः। तत्र पूरकपाठाः इति भवन्ति, भवन्तः सर्वे इदानीमेव ज्ञातवन्तः इति भावयामि। तत्र अद्यतन विषयः ध्रुवः, पूरकपाठस्य विषयः ध्रुवः इति। वयं यदा भक्तिविषयः आगच्छति तदा एकलव्यस्य गुरुभक्तिः इति वदामः। एवमेव अस्यामेव कक्ष्यायां गतसप्ताहे मारुतेः महिमा इत्यस्मिन् पद्यपाठे वयं मारुतेः भक्तिः कथमासीत्, श्रीरामस्य परमभक्तः इति अवलोकितवन्तः। एवमेव यदा भक्तिविषयः प्रतिष्ठापितः भवति तत्र सर्वत्र ध्रुवस्यापि नाम अतीव प्रसिद्धं। सः महता प्रयत्नेन कठोरेण तपसा स्वकीय विचारं स्थापितवान्, अपि च जीवने महत् साधितवान्। एषः ध्रुवः। समीचीनं पश्यामः। एवम् अस्ति अयं गद्यभागः। आसीत् पुरा उत्तानपादो नाम भूपालः, तस्य सुनीतिः सुरुचिः इति द्वे भार्ये आस्तां। सुनीतेः ध्रुवः इति, सुरुचेः उत्तमः इति च द्वौ सुतौ आस्तां। पश्यन्तु, यदा गद्यभागः पठ्यते एवं तत्र अन्वयः करणीयः। पुरा उत्तानपादो नाम भूपालः आसीत्। पुरा नाम पूर्वं, कदाचित् भूपतिः आसीत्, चक्रवर्ती आसीत्, महाराजः आसीत्। तस्य नाम किम्? उत्तानपादः। द्वे भार्ये आस्तां, महाराज्ञी इति वदामः। भार्ये द्वे आस्ताम्। एकस्याः नाम सुरुचिः, अपरस्याः नाम सुनीतिः। द्वयोरपि पुत्रस्य जन्म अभवत्। सुनीतेः पुत्रस्य नाम ध्रुवः, सुरुचेः पुत्रस्य नाम उत्तमः इति। एवं तत्र सिंहासने महाराजः उपविष्टवान्। पश्यन्तु प्रियछात्राः, द्वे भार्ये आस्ताम् इति उक्तं। तयोः नाम अस्ति सुरुचिः सुनीतिः। अग्रे गच्छामः। अत्र तर्हि व्याकरणांशः कः? पश्यामः। भूपालः इत्युक्ते राजा, पृथ्वीपालः, चक्रवर्ती इति भवति। भार्या इत्युक्ते स्त्रीलिंग, प्रथमा विभक्ति द्विवचनरूपं। भार्ये, शाला शाले शालाः, भार्या भार्ये भार्याः, आकारान्त स्त्रीलिंगरूपं। ज्ञातं खलु? अर्थः अभवत् वा? समीचीनम्। आसीत् बहुवारम् आगतमस्ति। आसीत्, अस्ति इति लट्लकारस्य रूपम्, आसीत् इति लङ्लकारस्य रूपं, प्रथमपुरुष एकवचनम्। आस्ताम् इति अस्ति। आसीत्, आस्ताम्, आसन् इति वदामः। लङ्लकारस्य प्रथमपुरुषस्य द्विवचनरूपं। सुतावास्तां, पुनः लङ्लकारस्य रूपं। सुतौ प्लस् आस्ताम् इति विभज्य लिखितमस्ति। पश्यन्तु, अत्र यान्तवान्तादेश सन्धिः। एवमेव सुरुचिरिति, अत्रापि सुरुचिः प्लस् इति विभज्य लिखितमस्ति। पश्यन्तु सावधानेन, विसर्गरेफादेश सन्धिः। यावत् साध्यं सावधानेन वदामः। भवन्तः सर्वे लिखन्तु। व्याकरणविषयं यदि लिखन्ति भाषायाः विकासः भवति। व्याकरणं विना भाषा नास्ति, भाषां विना व्याकरणं नास्ति। समीचीनम्।
अग्रे गच्छामः। पश्यन्तु प्रियछात्राः, अग्रे किं जातं? राज्ञः सुरुच्यां तदपत्ये उत्तमे च महती प्रीतिः आसीत्, यतः सा कनिष्ठा सुन्दरी, अपि च युवतिरपि आसीत्। युवतिश्च सुनीत्यै तत्पुत्राय ध्रुवाय च नृपः न अत्यन्तं स्पृहयति स्म। वयं कुटुम्बे यदा पत्नीद्वयं पश्यामः अथवा द्वे भार्ये यस्य भवतः, तदा सहजतया कालक्रमेण एकस्याम् अतीव आसक्तिः, अपरस्यां किञ्चिदिव आसक्तिः दृश्यते। अद्यापि समाजे एतादृश उदाहरणं लभ्यते। सहजतया महाराजस्य कस्यां विषये अतीव आसक्तिः? तर्हि सुरुचिविषये महती प्रीतिः आसीत्। किमर्थं? सा कनिष्ठा नाम द्वितीया आसीत्, अपि च द्रष्टुं सुन्दरी आसीत्, अपि च युवतिः आसीत्। एतत् कारणत्रयम् आसीत्। राजा सर्वदा सुरुचिविषये एव वार्तालापं करोति स्म, तया सह एव सम्भाषणम्। एवं किं जातं? जीवने असामरस्यं सञ्जातं। सामरस्यं नासीत्, कश्चन भेदभावः तत्र सञ्जातः। अग्रे किं जातं तर्हि? महती हानिः जायते। सामरस्यं नास्ति इति कारणतः अग्रे हानिः जायते। सः महाराजः किं करोति स्म? ध्रुवविषये सर्वदा अनादरः। अग्रे किं भवति पश्यामः। पश्यन्तु, ध्रुवस्य कथा अनुवर्तते। अग्रे किं जातम् आचार्य? पश्यामः। एकदा राज्ञः अंके उत्तमः उपाविशत्। तं वीक्ष्य ध्रुवोऽपि अंके उपवेष्टुम् इच्छन् आगतः। तदसहमाना सुरुचिः नृपतेः समक्षं ध्रुवम् अवदत्। पश्यतु, कदाचित् एवं प्रसङ्गः आसीत्। राजा उपविष्टवान् सिंहासने। कश्चन तत्र आगत्य, नाम उत्तमः तत्र आगत्य तस्य अंके उपविशति। नाम अंके नाम त्वडेय मेले इत्यर्थः। त्वडेय मेले कुಳಿತುಕೊಳ್ತಾನೆ। तद्दृष्ट्वा ध्रुवस्यापि मनसि इच्छा सञ्जाता, तर्हि अहमपि उपवेष्टुम् इच्छामि इति सः आनन्देन सोत्साहं गच्छति। नृपतेः समक्षं ध्रुवम् अवदत् सुरुचिः। तत्प्रसङ्गं दृष्ट्वा, दृश्यम् अवलोक्य सुरुचिः तूष्णीं न तिष्ठति, विरोधं करोति। नैव, भवान् न उपविशतु इति विरोधं करोति सुरुचिः। पश्यतु, व्याकरणांशाः एवं वर्तन्ते। वीक्ष्य नाम ल्यप्रत्ययः ल्यबन्ताव्ययम्, इच्छन् शत्रुप्रत्ययः वर्तमानकृदन्तः। एवमेव पठन् गच्छन् तिष्ठन् क्रीडन् लिखन् इत्यादि ज्ञातव्यम्। आगतः क्तप्रत्ययः भूतकृदन्तः। भवन्तः जानन्ति, बहुधा एतादृश कृदन्तस्य प्रयोगः अत्र आगतः अस्ति। अवदत् लङ्लकारः प्रथमपुरुषे एकवचनं, वदति इति लट्लकारस्य रूपं। वदति अवदत्, पठति अपठत्, लिखति अलिखत्। एवं अ इति यदि वर्णस्य श्रवणं भवति, सामान्यतः वदामः लङ्लकारस्य रूपं। तत् प्लस् असहमान, तद् असहमान जस्त्वसन्धिः। एवमेव ध्रुवोऽपि अत्र सन्धित्रयं दृश्यते। सावधानेन पश्यन्तु। ध्रुवः प्लस् अपि, ध्रुवो प्लस् अपि, ध्रुवोऽपि, पूर्वरूपसन्धिः। प्रथमं विसर्गस्य उकारादेशः, अनन्तरं गुणः, अनन्तरं पूर्वरूपसन्धिः। एवं सन्धित्रयं दृश्यते। सावधानेन प्रश्नस्य उत्तरं लेखनीयं। ज्ञातं समीचीनम्। एवं ध्रुवः यदा आनन्देन अग्रे गच्छति, अहमपि उपविशामि इति सहजतया गच्छति। ध्रुव, मा रोह नृपतेः अंकं, मम सुतः उत्तमः एव अंकम् आरोढुम् अर्हः। स एव पितुः प्रियतमः, न त्वं। दूरं गच्छ शीघ्रम् इति तर्जयति। उच्चैः वदति, कठोररूपेण कथयति। किमिति?
मम पुत्रः उत्तमः योग्यः अस्ति, भवान् अनर्हः अस्ति, भवतः अर्हता नास्ति इति साक्षात् राज्ञः सन्निधौ सुरुचिः ध्रुवम् उद्दिश्य वदति, विरोधं प्रकटयति। कथं सुरुच्याः स्वभावः आसीत् वयम् अत्र ज्ञातुं शक्नुमः प्रियछात्राः। न त्वं दूरं गच्छ शीघ्रम् इति वदति। मा रोह नाम लोट्लकारस्य रूपम्। अव्ययानि सन्ति, न इति अव्ययम्, एव इति अव्ययं भवन्तः जानन्ति। एवम् अव्ययानां प्रयोगः बहुत्र दृश्यते। व्याकरणांशाः सुतः आत्मजः, आरोढुं तुमुन् प्रत्ययः, तुमुन्नन्ताव्ययं, गच्छ इत्युक्ते लोट्लकारस्य मध्यमपुरुषे एकवचनम्। एवमेव देहि, पाहि, कुरु, वद, सत्यं वद, धर्मं चर इत्यादि वदामः। तत्र सर्वत्रापि लोट्लकारस्य मध्यमपुरुष एकवचनं वयं पश्यामः। रोह अत्रापि लोट्लकारः मध्यमपुरुष एकवचनं। ज्ञातं खलु प्रियछात्राः, पश्यन्तः सन्ति? समीचीनं। रोह लोट्लकारः मध्यमपुरुष एकवचनम्। एव प्लस् अङ्कं सवर्णदीर्घसन्धिः। एवम् अत्र व्याकरणविचाराः वर्तन्ते। अग्रे गच्छामः। समीचीनं। पश्यन्तु, तदा एषः खिन्नः जातः, दुःखितः जातः। कः? बालः ध्रुवः। इतोपि बालकः सः, पञ्चवर्षीयः बालकः। पश्यतु कथं शिरसः उपरि स्वहस्तं संस्थाप्य मातुः समीपम् आगतवान्। तत्र कः प्रसङ्गः जातः, कथम् अहम् अवमानितः इति सः निरूपयति, विवृणोति। पश्यन्तु, तस्याः वचनेन अतीव दुःखितः ध्रुवः रुदन् मातुः समीपम् अगच्छत्, सर्वं वृत्तान्तं न्यवेदयत्। एवं सिंहासने यदा महाराजः उपविष्टवान्, तत्र किं जातम् इति प्रसङ्गस्य विवरणं करोति। ध्रुवः रुदन् एव नाम रोदनं कुर्वन् एव तत्र आगच्छति। अपि च किमर्थं सुरुचिः एवं कथितवती, मम उपरि किमर्थं कोपः अस्ति, अहं न जानामि मातः, अहं न जानामि, कृपया कारणं वदति वा? एवम् अपमानः किमर्थं मम विषये इति सः बहुधा न्यवेदयत्, निवेदनं कृतवान् इत्यर्थः। वृत्तान्तं नाम इतिवृत्तम् इत्यर्थः। किं प्रवृत्तम् इति सः उक्तवान्। तर्हि अत्र व्याकरणविचारः अस्ति वा? पश्यामः। तस्य, तस्याः, कस्य, कस्याः। एवं पुल्लिङ्गे स्त्रीलिङ्गे भेदः कथं भवति इति ज्ञातव्यः। तस्याः स्त्रीलिङ्गरूपं षष्ठीविभक्तेः एकवचनं, मातुः स्त्रीलिङ्गरूपम्। एवं पितुः यदि भवति पुल्लिङ्गरूपं भवति। ऋकारान्त स्त्रीलिङ्गमातृशब्दः षष्ठीविभक्तेः एकवचनरूपं। रुदन् यथा गच्छन् पठन् इति शत्रुप्रत्ययान्तः पूर्वम् अवलोकितः। अगच्छत् जानन्त्येव। न्यवेदयत्, नी प्लस् अवेदयत् एण्सन्धिः। एवमेव लङ् लकारः प्रथमपुरुष एकवचनम्। अग्रे गच्छामः। समीचीनं। पश्यन्तु, कथमहं पितुः प्रियः भवेयं, कथं वा सिंहासनम् आरोढुं योग्यः भवेयम् इति अपृच्छत्। एवम् अद्य अवमानः जातः, कदा सम्मानः भवति, पुरस्कृतः कथं भवेयं, सर्वदा एवमेव अनुभवामि वा? इतोपि बालः किमपि न जानाति। अतः सहजतया सः पृच्छति मातरं, कदा अहं सम्मानितः भवेयं। विधिलिङ्लकार उत्तमपुरुष एकवचनम्। आरोढुं योग्यः भवेयम् इति पुनः पुनः पृच्छति। अग्रे गच्छामः। अत्र पितुः इति आगतम्। अहम् इदमिदानीम् उक्तवान्, मातुः इति स्त्रीलिङ्गे, पितुः इति पुल्लिङ्गे। आरोढुम् इति अस्ति, तुमुन् प्रत्ययान्तः तुमुन्नन्त अव्ययम्।
गन्तुं पठितुं लेखितुं वक्तुं श्रोतुं इत्यादि पश्यामः वयं। भवेयं पठेयं लिखेयं विधिलिङ्गलकार उत्तमपुरुष एकवचनं। भवति इति लट्लकारे, भवेत् इति विधिलिङ्गलकारे। अपृच्छत् जानन्ति, यत्र अ इति आगच्छति सामान्यतः अपठत् अगच्छत् लङ्लकारस्य रूपाणि। अर्थः अभवत् समीचीनम्। अग्रे गच्छामः। तदा सुनीतिः विलपन्ती सगद्गदम् आह, वत्सा त्वं निर्भाग्यायाः मम सुतः, अतः एव ते न अधिकारः। भगवतः कृपया विहीनाः एवमेव परिभवं मुहुर्मुहुः प्राप्नुवन्ति। सामान्यतः यदा स्वजीवने अतीव कष्टम् आपतितं भवति तदा वयं किं वदामः? एतत् सर्वं विधिलिखितं, किं कुर्मः, अस्माकं हस्ते नास्ति इति वदामः। सर्वं विधिलिखितं, ಎಲ್ಲ ನಮ್ಮ ಹಣೆ ಬರಹ ಅಂತೇಳಿ ಹೇಳ್ತೀವಿ, ಏವಂ ವದಾಮಃ। ತದ್ವತ್ ಅತ್ರಾಪಿ ಸುನೀತಿಃ ಪುತ್ರಂ ವದತಿ, ಭವಾನ್ ಭಾಗ್ಯಶಾಲಿ ನ, ಮಮ ಪುತ್ರಃ ಖಲು, ಅತಃ ಭವಾನ್ ಏವಂ ಅವಮಾನಿತಃ अपमानितः, भवतः अधिकारः नास्ति इति कारणं वदति। तदा इतोपि खिन्नः जातः, अतीव दुःखम् अनुभूतवान् ध्रुवः। तर्हि उपायः अस्ति वा? अवश्यम् उपायः अस्ति। अतः माता वदति, पुत्रं वदति, कश्चन उपायः अस्ति। किमिति चेत् अग्रे निरूपयति। विलपन्ति शत्रुप्रत्ययान्तः स्त्रीलिङ्गरूपं, वत्स भो शिशो इत्यर्थः संबोधन प्रथमा विभक्ति एकवचनं, त्वम् इति युष्मत् शब्दस्य रूपं प्रथमा विभक्तिः, भाग्यं निर्भाग्यं विरुद्धार्थकपदम्, अत एव अतः एव अत एव एवं तत्र विभज्य पदस्य अर्थः ज्ञातव्यः। समीचीनं। मुहुर्मुहुः नाम पुनः पुनः इत्यर्थः, भूयो भूयो नमांसि इति वदामः खलु, तद्वत्। एवं मम इति त्रिलिङ्गकः षष्ठीविभक्तेः एकवचनरूपं, विलपन्ति इति अस्ति शत्रुप्रत्ययान्तः, प्राप्नुवन्ति लट्लकारः प्रथमपुरुषस्य बहुवचनं, न अधिकारः नाधिकारः सवर्णदीर्घसन्धिः। ज्ञातं खलु प्रियछात्राः? अग्रे गच्छामः। पश्यन्तु, भगवन्तं नारायणं सर्वलोकशरण्यं शरणमुपगच्छ, यतः स एव सर्वासाम् आपदां भिषक् इति माता वदति। सर्वदा वदामः, यदि देवः अनुगृह्णाति सर्वमपि सिद्ध्यति। देवानां स्वभावः एषः, यः भक्त्या किमपि प्रयच्छति अथवा भक्त्या नमति अथवा भक्त्या स्तवनं करोति, स्तौति, तस्य प्रार्थनां सः अंगीकरोति, केवलं तावदेव न अनुगृह्णाति ससन्तोषम्। एतत् इतिहासेन वयं ज्ञातुं शक्नुमः। अतः अत्रापि एषः प्रसङ्गः अस्ति। भवान् यदि भगवन्तं नारायणं स्तौति, भवान् यदि तस्य स्तवनं करोति, तर्हि अवश्यं सः अनुगृह्णाति, भवतः अधिकारः आगच्छति, नाम भवतः शाश्वतपदवी लभ्यते, भवान् प्राप्नोति शाश्वतपदवी इति माता उत्तरं वदति, मार्गदर्शनं करोति। पश्यतु, भगवन्तं नारायणं सर्वलोकशरण्यं, नारायणः नाम महाविष्णुः, अन्तर्बहिश्च नारायणः इति उपनिषत् निरूपयति। अतः यदि शरणं गच्छति, प्रार्थनां करोति, सः अवश्यं सन्तुष्टः भवति, अपि च भवतः आपत् दूरं गच्छति, नाम भवान् अवश्यम् अनुगृहीतः भवति इति माता कथयति। पश्यन्तु, मुहुर्मुहुः ज्ञातमस्ति, भिषक् नाम वैद्यः, सर्वासां नाम स्त्रीलिङ्गरूपं षष्ठीविभक्तेः बहुवचनम्, अपगच्छ नाम अप इति उपसर्गः, अपगच्छ लोट्लकारस्य मध्यमपुरुषस्य एकवचनरूपं। समीचीनं। पश्यन्तु, पञ्चवर्षीयः ध्रुवः मातुः अनुमत्या
नारायणं साक्षात्कर्तुं घोरमरण्यं प्रस्थितः। मार्गे नारदात् वासुदेव मंत्रोपदेशं परिगृह्य घोरं तपः आचरत्। एषः इतोपि पञ्चवर्षीयः बालकः एषः किं कृतवान्? मातुः अनुमतिं प्राप्य तर्हि अहं नारायणस्य समीपं गच्छामि, नाम नारायणमुद्दिश्य तपः आचरामि इति सः वनं गच्छन् आसीत्। मार्गे नारदमहर्षिः लब्धः। नारदमहर्षेः दर्शनं जातं। सः नारदमहर्षिः वासुदेवमन्त्रस्य उपदेशं कृतवान्। ओम नमो भगवते वासुदेवाय एवं रूपेण वासुदेवस्य मन्त्राः सन्ति। तत् सः उपदिष्टवान्। एवम् उपदेशं प्राप्य घोरं तपः आचरत्। एषः बालकः इतोपि आत्मविश्वासेन गच्छति, वृक्षस्य अधः उपविशति, घोरं तपः आचरति। कठोरं तपः, घोरं तपः इति वदामः। व्याकरणविचाराः एवं सन्ति। प्रियछात्राः, साक्षात्कर्तुम् इत्यत्र तुमुन् प्रत्ययः, तुमुनन्त अव्ययं, प्रस्थितः त प्रत्ययः, भूतकृदन्तः, स्था इति धातुः, प्र इति उपसर्गः, नारदात् पुल्लिङ्गः, पंचमी विभक्तिः, आचरत् लङ्लकारस्य रूपं, मातुः अनुमत्या विसर्गस्य रेफादेशः। समीचीनं। मातुः प्लस् अनुमत्या, मातुरनुमत्या। ज्ञातं खलु प्रियछात्राः? अग्रे गच्छामः। पश्यतु कथम् एकेनैव पादेन स्थित्वा तपसि मग्नः अस्ति बालः ध्रुवः, इतोपि पञ्चवर्षीयः। तर्हि तस्य तपः कथम् आसीत्? अतीव कठोरम् आसीत्। निद्रां त्यजति, आहारं त्यजति, पानीयमपि त्यजति। चिरं हरिम् अध्यायत्, ध्यानं कृतवान् इति तात्पर्यं। पश्यतु, निद्राम् आहारं पानीयञ्च परित्यज्य चिरं हरिम् अध्यायत्। सर्वदा तस्यैव ध्याने निरतः आसीत् ध्रुवः। ओम नमो नारायणाय इत्यादि रूपेण नारायणमेव स्मरन् तपः आचरितवान्। भगवन्तं महाविष्णुमेव स्मरन् बहुधा प्रार्थितवान्। मनसि एव मम कष्टं दूरीकरोतु इति प्रार्थितवान्। अहं सम्मानितः भवेयं तथा अनुगृह्णातु इति प्रार्थितवान्। अतः एकाग्रता आवश्यकी। अर्थः अभवत्। पश्यामः, यदा भक्त्या प्रार्थयति, भक्त्या निवेदयति, सदा भगवान् प्रत्यक्षः भवति। एतत्तु देवानां स्वभावः। भक्तिवश्यः भगवान् तस्य पुरतः प्रादुरभवत्। पश्यतु, भगवतः नारायणस्य साक्षात्कारः जातः। सुदर्शनचक्रधारी, पश्यतु, मालाधारणं कृत्वा सः प्रत्यक्षः जातः। शङ्खचक्रगदाधरः इति वर्ण्यते। साक्षात् भगवान् नारायणः तत्र आगतः अस्ति। किम् इच्छति भवान् इति भक्तं पृच्छति भगवान् नारायणः। सुन्दरमस्ति खलु? अग्रे गच्छामः। पुरतः विरुद्धपदं पृष्ठतः इति तस्य पुल्लिङ्ग षष्ठी विभक्ति एकवचनरूपं प्रादुरभवत्। लङ्लकारस्य प्रथमपुरुष एकवचनरूपं। समीचीनं। दर्शनमात्रेण पुलकितः ध्रुवः बहुधा अस्तौत्। सन्तुष्टो भगवान् विष्णुः। अतः सर्वदा प्रयत्नः विधेयः। दर्शनमात्रेण पुलकितः ध्रुवः बहुधा अस्तौत्। नारायण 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 इति बहुवारं प्रार्थितवान्। भो देव, मम प्रार्थना अस्ति, यथा सफला भवति तथा अनुगृह्णातु इति निवेदयति। अत्र व्याकरणविचारः एवम् अस्ति। सन्तुष्टः तप्रत्ययः भूतकृदन्तः, विष्णुः पुल्लिङ्गः, अस्तौत् इति लङ्लकारस्य रूपं। ज्ञातं खलु प्रियछात्राः? यदा साक्षात्कारः जातः, एषः प्रार्थनां कृतवान्, वत्स चिरकालम् इदं राज्यं धर्मेण पालय इत्यनुगृह्य ध्रुवं पदम् अयच्छत्।
नाम शाश्वतं पदम् अयच्छत् अग्रे शुभं भवतु इति अनुगृह्णाति भगवान् नारायणः। समीचीनं। धर्मेण पुल्लिङ्गः तृतीयाविभक्ति एकवचनम्, अयच्छत् लङ्लकारः प्रथमपुरुषे एकवचनं, पालय लोट्लकारः मध्यमपुरुषे एकवचनम् इत्यनुगृह्य इति प्लस् अनुगृह्य एण् सन्धिः। इदानीम् अधीतस्य विषयस्य दृढीकरणार्थं कश्चन क्रियाकलापः प्रदत्तः, सावधानेन पश्यन्तः वयम् अग्रे गच्छामः। पश्यन्तु, आवरणस्थितशब्दस्य अर्थं ज्ञात्वा अक्षराणि सम्यक् योजयत। एषः बादरायणः, तर्हि एषः कः? तत्र अक्षराणि व्यत्यस्तानि सन्ति, अर्थानुगुणं तेषां संयोजनं सम्यक् करणीयं। कुर्वन्तु, प्रयत्नं कुर्वन्तु। समीचीनं। वेदव्यासः, साधु उत्तरं। द्वितीयः प्रश्नः, एषा देवभाषा, एषा देवभाषा, विपरीतरूपेण अक्षराणि सन्ति, अर्थानुगुणं योजयन्तु। समयं ददामि। लिखन्ति वा? समीचीनम्। अमरवाणी, किमिति? अमरवाणी, बहु समीचीनं। पश्यन्तु, द्वितीयक्रियाकलापः माता इति अस्ति, तत्र अन्यवर्णेन अन्यानि पदानि सन्ति। पुत्रः, जनकः, जननी, राजा, काननम्, एतानि पदानि सन्ति। तर्हि माता इत्यस्य किं पदं साधुपदं भवति, सुष्ठु भवति? चिन्तयन्तु। समीचीनम्, उत्तरं बहु समीचीनं। जननी इत्यर्थः। माता इत्यस्य समानार्थकपदं जननी। एवमेव अपत्यम् इति अस्ति। अपत्यं किम् उत्तरं चिन्तयन्तु। पुत्रः, बहु समीचीनं। पश्यन्तु, भूपालः इति अस्ति, बहु समीचीनं, राजा इति उत्तरम्। एवमेव अरण्यम् इति अस्ति, काननम् इति पर्यायपदं। पश्यन्तु, पिता इत्यस्य जनकः इति समानार्थकपदम्। एवं क्रियाकलापः। गृहकार्यम् एकवाक्येन उत्तरं लिखत। एवमेव के मुहुर्मुहुः परिभवं प्राप्नुवन्ति। एवमेव पश्यन्तु, ध्रुवः नारायणं साक्षात्कर्तुं कुत्र प्रस्थितः? भगवतः दर्शनेन पुलकितः ध्रुवः किम् अकरोत्? समीचीनं। भगवतः दर्शनेन पुलकितः ध्रुवः बहुधा अस्तौत् इति उत्तरं। सन्तुष्टः भगवान् विष्णुः किम् अकरोत्? सन्तुष्टः भगवान् विष्णुः ध्रुवं पदम् अयच्छत्। इदानीम् अन्यविधप्रश्नः। 10 वाक्यैः उत्तरं संस्कृतेन, कन्नडभाषया, आङ्ग्लभाषया वा लिखत। ध्रुवकथां संगृह्य लिखत। यदा एकाग्रता भवति, प्रयत्नः भवति, भक्तिः भवति, तदा वयं किमपि जीवने साधयितुं शक्नुमः, प्राप्तुं शक्नुमः। ज्ञानस्य प्राप्तिः भक्त्या एव भवति। यदि ज्ञानस्य वर्धनं करणीयं तर्हि भक्तिः आवश्यकी इति एषः पाठः निरूपयति। अतः ध्रुवः इति पाठस्य सारांशः सर्वदा एकाग्रता आवश्यकी, परिश्रमः आवश्यकः, भक्तिः आवश्यकी। तदा एव जीवने वयं किमपि साधयितुं शक्नुमः, तेन आनन्दं प्राप्तुं शक्नुमः, शान्तिः भवति, सुखं प्राप्नुमः। शुभं भूयात्। धन्यवादाः। वदतु संस्कृतं, जयतु भारतं। प्रियछात्राः, शुभं भूयात्।